ॐ नमः शिवाण श्रव नमस्तुभ्यं भगवते शङ्कराय महात्मने जगदुत्पत्तिविनाशानां हेतवे मोक्षहेतवे सर्वदेवाधिदेवाय पार्वतीपतये नमः योगी मुनीन्द्राणां त्वमेव परमागतिः ब्रह्माण्डगोलके देव दयालुनां त्वमग्रणी अत एवोल्बलं पीतं त्वया लालालं गंगाधर महादेव चञ्चरालं कृतमस्तक परमेश्वर मां पाहि भयं वारय वारय सर्वपापं प्रशमय सर्वतापं निवारय दुःखं हर हराशेषं मृत्युं विद्रावय द्रुतं स्तुतिं कर्तु न मे शक्तिस्तव वाग्गत्यगोचर देहि सत्सङ्गतिभकितं निश्चलन् त्वयि शङ्कर सर्वारिष्टं परिहर सर्वशत्रुर्विनाशय दारिद्र्यं हर सर्वेश सर्वान् कामान् प्रपूरय मुखे नाम रूपं हृदये त्वत्पदाम्बुजं मम स्तुते नमः साम्ब प्रसन्नो भव सर्वदा त्वदर्शनविधिं जाने न भक्तिस्त्वयि मे हृदि अथप्यनुग्रहाणेश केवलमन्दययोद्धर